विश्रान्तम् समरी चिन्तयास्तिकम् रावणम् जाग्रतो दुष्ट्या युद्धाय समुपस्थितम् दैवतेश्च समागम्य द्रष्टुमप्यागतोरणम् उपागम्य हविद्राम मगस्त्यो भगवान् ऋषिः राम राम महाबाहो सुगुह्यम् सनातनम् येन सर्वान् नरीन् वत्सा समरे विजयिष्यसि आदित्य हृदयम् पुण्यम् सर्वसिद्धृ विनाशनम् जयावहम् जपे नित्यमक्षयम् परमम् शुभम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् मयूर्वर्धनमुत्तमम् रश्मिमन्तम् समुद्यन्तम् देवासुर नमस्कृतम् पूजयस्व दिवस्वन्तम् भास्करम् भुवनेश्वरम् सर्वदेवतात्मको हेश तेजस्वी रश्मिभावनः एष देवासुरगणा लोकान् पातिभवस्तिभिः एष ब्रह्मश्च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदत्तालो यमः सोमो यवाम्पतिः नरो बसवः सान्ध्या अश्विनौ मारुतो मनुः वायुर्वह्निः प्रजाः प्राणा ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्याः खगः पूषा खभस्तिमान् सुवर्ण सदृशो भानुः सुवर्णरेता दिवाकरः हरिध्वसा सहस्राक्षी सप्तसप्तिर्मरीचिमान् तिमिरोन्मथन शम्भू सप्ताष्टमार्ताण्डाम् सुमान् हिरण्यगर्भ शिशिर सप्तनो भास्करो रविः अग्निगर्भोदिते पुत्रा शङ्कः शिशिरनाशनः व्योमनाथस्तमो वेधी रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः पादपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः नक्षत्र ग्रहतारणा मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मा नमोऽस्तु ते नमः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानाम् पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः समुघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषाम् पतये नमः सप्तचामीकराभाय भग्नये विश्वकर्मणि
మోహినిజ్ఞాయ రవయే లోక సాక్షిణే నాసాయ క్లేశ వైభూతం తథైవ సృజతి ప్రభువః ప్రాయత్యేష తపత్యేష పశ్యత్యేష గభస్తిభిః ఏష సుప్తేషు జాగ్రత్తి భూతేషు పరినిష్ఠతః ఏష చైవాగ్నిహోత్రం చ ఫలం చైవాగ్నిహోత్రిణాం వేదాశ్చ తథవశ్చైవ కృతూనాం ఫలమేవ చ యాని కృత్యాని లోకేషు సర్వయేషు కవిః ప్రభుః యేన మాపత్సు కృత్యేషు కాంతారేషు భయేషు చ కీర్తియన్ పురుషః కశ్చిన్నావసీదతి రాఘవ పూజయా స్వైనమేకాగ్రో దేవదేవం యుద్ధేషు విజయిష్యసి అస్మిన్ క్షణే మహాబాహో రావణం త్వం వదిష్యసి ఏవ ముక్త్యా తదాగస్తో జగామ చ యథాగతం యే తచ్చత్వా మహాదేయా నష్టసోహో భవత్తరా ధారయామాస సుప్రీతో రాఘవః ప్రయతాత్మవాన్ ఆదిత్యం ప్రేక్ష జప్త్యాదు పదం హర్షమవాప్తనవాన్ త్రిరాచమ్య శుచిః భూత్వా ధనురాదాయ వీర్యవాన్ రావణం ప్రేక్ష హృష్టాత్మా యుద్ధాయ సముపాగమన్ సర్వయత్నేన మహతా వధే తస్య ధృతో భవత్ అధరవివద నిరీక్ష రామం ఉదితమానః పరమం హృషమాణః నితీచరపతి సంశయం విదిత్వా సురగణ మధ్య గతో సర్వరేతి ప్రచండం
मार्तांडाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे बास्वते सर्वभक्षाय रौद्राय वपुषे नमः। समुग्नाय हिमग्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। सप्तचामीकराभाय भग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे। नासाय केशवैभूतं तथैव सृजति प्रभुः जायत्येष तपत्येष पश्यत्येषाघपत्तिभिः। येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा। वेदाश्च कथवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु प्रविप्रभुः। येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव। पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एव मुक्त्या तदागस्तो जगाम च यथागतम्। एतच्छक्त्वा महादेव नष्टो हर्षमवाप्तनवान्। त्रिराचम्या शुचिर् भूत्वा धनुरादाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमन्। सर्वयत्नेन महता वधे तस्य द्रुतोऽभवत् अधरविवद निरीक्ष्य रामम् उदितमानः परमम् हृषमाणः। निशीचरपति संशयम् विदित्वा सुरगणमध्य गतोत्सर्वरेति। प्रचंडं
नक्षत्र ग्रह तारणा मधिपो विश्वभावना
पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः समोग्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय भग्नये विश्वकर्मणे नमस्तमोभिनिघ्नाय रवये लोकसाक्षिणे नासाय केशवैभूतम् तथैव सृजति प्रभुः जायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कथवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव पूजया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत्त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छक्त्वा महादेव धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्तनवान् त्रिराचम्य शुचिः भूत्वा धनुरादाय यत्नेन महतावधे तस्य द्रुतोऽभवत् अधरविवद निरीक्ष्य रामम् मुदितमानः परमम् हृषमाणः निशीचरपति संशयम् विदित्वा सुरगणमध्य गतोत् सर्वरेति Yeah.
सप्तसप्तिर्मरीचिमा तिमिरोन्मथन शम्भू
सप्ताष्टमार्ताण्डाम् सुमा हिरण्यगर्भशिशिरसप्तनो भास्करो रविः अग्निगर्भोदितेः पुत्रा शङ्खः शिशिरनाशनः व्योमनाथस्तमो वेधि रुक्मजु सामपारगः घनवृष्टि रपामित्रो विन्ध्यावीधिप्लवङ्गमः पातपी मण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विशो महातेजो रक्तः सर्वभवोद्भवः पूर्वाय गिरये पश्चिमायात्रये नमः ज्योतिर्कणानां पतये दिनाधिपतये नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नमः उग्राय वीराय सारंगाय नमो नमः नमः पद्मप्रबोधाय मार्तांडाय नमो नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे वास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय मितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः सप्तचामीकराभाय भग्नये विश्वकर्मणि नमस्तमोभिनिघ्नाय रवये नासाय केशवैभूतं तथैव सृजति प्रभुः जायत्येष तपत्येष पश्यत्येष गभस्तिभिः येष सुप्तेषु जाग्रति भूतेषु परिनिष्ठतः येष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणा वेदाश्च कतवश्चैव कृतूनां फलमेव च यानि कृत्यानि लोकेषु सर्वेषु रविः प्रभुः येन मापत्सु कृत्येषु कान्तारेषु भयेषु च कीर्तियन् पुरुषः कश्चिन्नावसीदति राघव जया स्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्या युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एव मुक्त्या तदागस्तो जगाम च यथागतम् एतच्छत्वा महादेजा नष्टशोको भवत्तरा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यं प्रेक्ष्य जप्त्या तु परं हर्षमवाप्नवान् त्रिराचम्या शुचिर् भूत्वा धनुराधाय यत्नेन महतावधे तस्य द्रुतोऽभवत् अधरविवद निरीक्ष रामं मुदितमानः परमं प्रहृशमाणः नितिचरपति संशयं विदित्वा
सुरगण मध्य गतो सर्वरे जी।